ॐ श्री परमात्मने नमः। ॐ श्री परमात्मने नमः। अथ पञ्चमोऽध्यायः। अर्जुन उवाच। सन्न्यासं कर्मणां कृष्ण पुनर्योगं च संससि यत्श्रेय एतयोरेकं तन्मे ब्रूहि सुनिश्चितम्। श्रीभगवानुवाच सन्न्यासः कर्मयोगस्य निःश्रेयसकराबुभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते। ज्ञेयः स नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते। साङ्ख्ययोगौ पृथक् बालाः प्रवदन्ति न पण्डिताः एकमप्यास्थितः सम्यग् उभयोर्विन्दते फलम्। यत्साङ्ख्यौ प्राप्यते स्थानं तद्योगैरपि गम्यते। एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति। सन्न्यासस्तु महाबाहो दुःखमाप्तुमयो गतः योगयुक्तो मुनिर्ब्रह्मा न चिरेणाधिगच्छति। योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मभूतात्मा
सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते, कुर्वन्नपि न लिप्यते। नैव किञ्चित् करोमीति, नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित्, युक्तो मन्येत तत्त्ववित्। पश्यन् शृण्वन् स्पृशन् जिघ्रन्, पश्यन् शृण्वन् स्पृशन् जिघ्रन् अस्नन् गच्छन् स्वपन् श्वसन्, अस्नन् गच्छन् स्वपन् श्वसन्। प्रलपन् विसृजन् गृह्णन्, प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि, उन्मिषन् निमिषन्नपि। इन्द्रियाणीन्द्रियार्थेषु, इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन्, वर्तन्त इति धारयन्। ब्रह्मण्याधाय कर्माणि, ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वा करोति यः, सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन, लिप्यते न स पापेन। पद्मपत्रमिवाम्भसा, पद्मपत्रमिवाम्भसा कायेन मनसा बुद्ध्या, कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि, केवलैरिन्द्रियैरपि। योगिनः कर्म कुर्वन्ति, योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये, सङ्गं त्यक्त्वात्मशुद्धये। युक्तः कर्मफलं त्यक्त्वा, युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम्, शान्तिमाप्नोति नैष्ठिकीम्। अयुक्तः कामकारेण, अयुक्तः कामकारेण फले सक्तो निबध्यते, फले सक्तो निबध्यते। सर्वकर्माणि मनसा, सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखं वसि, सन्न्यस्यास्ते सुखं वसि। नवद्वारे पुरे देहि, नवद्वारे पुरे देहि नैव कुर्वन्न कारयन्, नैव कुर्वन्न कारयन्। न कर्तृत्वं न कर्माणि, न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः, लोकस्य सृजति प्रभुः। न कर्मफलसंयोगम्, न कर्मफलसंयोगम् स्वभावस्तु प्रवर्तते, स्वभावस्तु प्रवर्तते। नादत्ते कस्यचित् पापम्, नादत्ते कस्यचित् पापम् न चैव सुकृतं विभुः, न चैव सुकृतं विभुः। अज्ञानेनावृतं ज्ञानं,
अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः तेन मुह्यन्ति जन्तवः ज्ञानेन तु तदज्ञानं ज्ञानेन तु तदज्ञानं येषां नासितमात्मनः येषां नासितमात्मनः तेषामादित्यवज्ञानं तेषामादित्यवज्ञानं प्रकाशयति तत्परं प्रकाशयति तत्परम् तद्बुद्धयास्तदात्मानः तद्बुद्धयास्तदात्मानः तन्निष्ठास्तत्परायणाः तन्निष्ठास्तत्परायणाः गच्छन्त्य पुनरावृत्तिं गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः ज्ञाननिर्धूतकल्मषाः विद्याविनयसम्पन्ने विद्याविनयसम्पन्ने ब्राह्मणे गविहस्तिनि ब्राह्मणे गविहस्तिनि सुनिचैव स्वपाके च सुनिचैव स्वपाके च पंडिताः समदर्शिनः पंडिताः समदर्शिनः इहैव तैर्जितः सर्गः इहैव तैर्जितः सर्गः येषां साम्ये स्थितं मनः येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म निर्दोषं हि समं ब्रह्म तस्माद् ब्रह्मणि ते स्थिताः तस्माद् ब्रह्मणि ते स्थिताः न प्रहृष्येत् प्रियं प्राप्य न प्रहृष्येत् प्रियं प्राप्य नोद्विजेत् प्राप्य च प्रियं नोद्विजेत् प्राप्य च प्रियं स्थिरबुद्धिरसम्मूढः स्थिरबुद्धिरसम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः ब्रह्मविद् ब्रह्मणि स्थितः बाह्यस्पर्शेष्वसक्तात्मा बाह्यस्पर्शेष्वसक्तात्मा विन्दत्यात्मनि यत्सुखं विन्दत्यात्मनि यत्सुखं स ब्रह्मा योगयुक्तात्मा स ब्रह्मा योगयुक्तात्मा सुखमक्षयमश्नुते सुखमक्षयमश्नुते ये हि संस्पर्शजा भोगाः ये हि संस्पर्शजा भोगाः दुःखयोनय एव ते दुःखयोनय एव ते आद्यन्तवन्तः कौन्तेय आद्यन्तवन्तः कौन्तेय न तेषु रमते बुधः न तेषु रमते बुधः शक्नोति हैव यः सोढुम् शक्नोति हैव यः सोढुम् प्राक्शरीरविमोक्षणात्
प्राक्शरीरविमुख्यणात् कामक्रोधोद्भवं वेगम् कामक्रोधोद्भवं वेगं सयुक्तः स सुखी नरः सयुक्तः स सुखी नरः योऽन्तः सुखोऽन्तरारामः योऽन्तः सुखोऽन्तरारामः तथान्तर्ज्योतिरेव यः तथान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणम् स योगी ब्रह्मनिर्वाणम् ब्रह्मभूतोऽधिगच्छति ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणम् लभन्ते ब्रह्मनिर्वाणम् ऋषयः क्षीणकल्मषाः ऋषयः क्षीणकल्मषाः छिन्नद्वैधायतात्मानः छिन्नद्वैधायतात्मानः सर्वभूतहिते रताः सर्वभूतहिते रताः कामक्रोधोऽभियुक्तानां यतीनां यतचेतसाम् अभितो ब्रह्मनिर्वाणम् वर्तते विदितात्मनां स्पर्शान् कृत्वा बहिर्बाह्यां सख्युस्सैवान्तरे भ्रुवोः प्राणपानौ समो कृत्वा नासाभ्यन्तरचारिणौ यतेन्द्रियामनोबुद्धिः मुनिर्मोक्षपरायणः विगतेच्छाभयक्रोधः यः सदा मुक्त एव सः भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम पञ्चमोऽध्यायः हरि ओम तत्सत्।
श्रीकृष्णार्पणमस्तु।